सर्वेभ्यः नमस्कारः। मम नाम परात्परः। भवतः सर्वे कुबेरस्य नाम श्रुतवन्तः एव। सः धनाधिपतिः, सः ऐश्वर्यवान् च। कुबेरः धनिकः इति कारणेन तस्य अतीव गर्वः आसीत्। देवताः तस्य गर्वं दृष्ट्वा बहु कुपिताः आसन्। तस्य गर्वभङ्गं केन कृतम् इति पश्यामः। नाटकस्य नाम कुबेरस्य गर्वभङ्गः। प्रणामः प्रभो। नन्दी किम् अभवत्? प्रभो, कुबेरः भवतः सन्दर्शनार्थं बहिः प्रतीक्षां कुर्वन् अस्ति। कुबेरः वा? किमर्थम्? अस्तु नन्दी, आहूयतु। अस्तु प्रभो। नारायण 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 नारायण। प्रणामः महेश्वरा, प्रणामः मातः। आगच्छतु नारद, कः विशेषः? कुबेरः भवतां समीपम् आगच्छन् अस्ति इति श्रुतवान्। सः तस्य ऐश्वर्यं गर्वं च प्रदर्शयितुम् इच्छन् अस्ति इति श्रुतवान् प्रभो। ओ एवं वा? अस्तु अस्तु, चिन्तां न करोतु नारद, वयं किमपि उपायं कुर्मः। अस्तु प्रभो, अहं गन्तुम् अनुमतिं प्रार्थयामि। शुभमस्तु। नारायण नारायण। प्रणामः प्रभो, प्रणामः मातः। कुबेर, भवतः आगमनस्य कारणं किम्? आं कुबेर, कः विशेषः? सर्वं कुशलम्? आं मातः, सर्वं कुशलम्। प्रभो, माता, भवन्तः एकवारं मम प्रासादनम् आगत्य मम आतिथ्यं स्वीकुर्वन्तु इति प्रार्थयामि। एवं वा? आं प्रभो, अद्य एव भोजनार्थं मम भवनम् आगच्छन्तु। भोजनार्थं वा? आं मातः, मम भवनम् आगत्य मम कृते आशीर्वादं करोतु इति मम इच्छा। जानामि जानामि। सत्यं सत्यं। भवन्तोः आगमनेन मम भवनं पावनं भवति। जानामि जानामि कुबेर, किन्तु प्रभो, अद्य एकादशी खलु? अस्माकम् उपवासः किल? सत्यं देवी। कुबेर, वयं भवतः आमन्त्रणम् अङ्गीकर्तुं न शक्नुमः। परन्तु महदेव, अहं सर्वं सज्जीकृतवान्। भवन्तौ न आगच्छतः चेत् मम बहु दुःखं भवति। तर्हि किं कुर्मः प्रभो? तर्हि गणेशं प्रेषयितुं शक्यते। गणेश? सम्यक् उपायं स्वामी। कुबेर, मम पुत्रं गणेशं भोजनार्थं नयतु। तस्मै भोजनं बहु रोचते। नमः माता पितरौ। गणेश, एषः कुबेरः। सः भवन्तं भोजनार्थं तस्य गृहं नेतुम् इच्छति। भवान् कुबेरस्य भवनं गच्छतु पुत्र। भोजनार्थं वा? सम्यक्, अहम् अवश्यं गच्छामि मातः। किं कर्तुं शक्यते? गणेश, आगच्छतु, गच्छामः। कुबेर, एकं विषयं वक्तुम् इच्छामि। अवश्यं मातः, आज्ञापयतु। एषः गणेशः भोजनप्रियः। एषः बहु खादति। चिन्ता नास्ति मातः। गणेश, आगच्छतु। स्वागतं गणेश।
अन्तः आगच्छतु। कुबेर, भवतः भवनं बृहत् सुन्दरं च अस्ति। धन्यवादः गणेश। भोजनालयं गच्छामः वा? आगच्छतु, आसनम् अलङ्करोतु। उदरपूर्णं भोजनं स्वीकरोतु गणेश। एतावत् भोजनं सिद्धम् अस्ति, भोजनं परिवेशयन्तु। गणेश, आरम्भं करोतु। स्वीकरोतु गणेश। पायसं परिवेशयन्तु, अन्नम् आनयन्तु। लड्डुकं बहु मधुरम् अस्ति, स्वीकरोतु गणेश। उत्तमम्। मोदकानि आनयन्तु, इतोपि परिवेशयन्तु। बहु सम्यक्, आनयन्तु आनयन्तु। खादतु गणेश, खादतु। इतोपि परिवेशयन्तु। भोजनं बहु रुचिकरम् अस्ति कुबेर। मम बुभुक्षा नाशान्ता। परिवेशयन्तु, आनयन्तु। पायसं मधुरम् अन्नम् आनयन्तु। प्रभो, पाकः समाप्तः। मधुरं मोदकं लड्डुकम् अपि समाप्तम्। सत्यं प्रभो, भोजनालये सर्वं भोजनं समाप्तं। गणेशः सर्वं खादितवान्। इतोपि किमपि परिवेष्टुं नास्ति प्रभो। किं सर्वं भोजनं समाप्तं वा? इतोपि किं कुर्मः, किं कुर्मः? कुबेर, मम बुभुक्षा नाशान्ता। कृपया भोजनं परिवेशयन्तु। हे महेश्वर, इदानीं भवानेव मां रक्ष प्रभो, रक्ष माम्। महादेव, भवतः शरणार्थी अहं, रक्ष प्रभो। कुबेर, किम् अभवत्? प्रभो, भोजनालयस्य सर्वं भोजनं समाप्तं, किन्तु गणेशस्य बुभुक्षा इतोपि न शान्ता। हो, चिन्ता मास्तु पुत्र गणेश, एतत् पायसं पिब, भवतः बुभुक्षा शान्ता भविष्यति। अस्तु ताता, इदानीम् अहं सन्तुष्टा। मम बुभुक्षा शान्ता। कुबेर, भवतः गर्वभङ्गं कर्तुम् एव अहं गणेशं प्रेषितवान्। महादेव, क्षमस्व प्रभो, क्षमस्व। उत्तिष्ठ कुबेर। प्रभो, भवतः कृपाकटाक्षात् इदानीम् अहं गर्वमुक्तः अभवम्। वागर्थाविगसम्पृक्तौ वागर्था प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। कुबेरस्य गर्वं गणेशः कथं नाशितवान् इति सर्वे दृष्टवन्तः किल। गणेशः चतुरतया कुबेरं गर्वात् मुक्तिं प्रापितवान्। अतः एव गणेशः विघ्नहर्ता इति प्रसिद्धः। अतः अस्माभिः अस्माकं सम्पत्तेः गर्वः न करणीयः।